ध्रुवन्पतिः ध्रुवन्तकेन्द्रजाग्निस्य राशन्धारयितान् ध्रुवं कल्याणात्मकगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलं मङ्गलं गोधनेन्द्राय महने गुणात्मने चक्रवर्ती तनोजाय सार्वभौमाय मङ्गलं दम्पत्यो आयुर्वश्यो यशो फलाभिवृद्ध्यर्थम् आयुरारोग्यैश्वर्याभिवृद्ध्यर्थम् अखण्ड लक्ष्मी प्रसाद फलत्यर्थं महालक्ष्मी महासरस्वती महागौरी देवी देवतानुग्रह करुणाकटाक्ष्य फलसिद्धिरस्तु ध्रुवन्तेराजावरणो ध्रुवन्तिवो बृहस्पतिः ध्रुवन्तकेन्द्रजाग्निस्य राशन्धारयितान् ध्रुवम् सौभाग्यवती अगु अखिलनु इच्ची मल्ली देवसेन सुब्रह्मण्येश्वर स्वामी देवस्थानमु नंदु विवाहमु చేయుటకు పెద్దల ఎదుట నిశ్చయించిన శుభలగ్న పత్రిక నిశ్చయ తాంబూలము చేతులు పెట్టండి.